श्रीहरये नमः। हरे रामेति कृष्णेति नाम संकीर्तनं सदा लोकक्षेमाय कुर्वन्तं प्रेमिकं सद्गुरुं भजे। श्रीमद्भागवतं पंचमस्कंधम अंजावद स्कंधम पद्यमावुं गद्यमावुं इरुक्कु अदुल एल्लारुक्कुम पदं पिरिच्चु पडिक्किरदु कोंजम श्रममा इरुक्कुम ओरलवु மூச்சு விட்டு படிக்கிற மாதிரி நான் இங்கே இப்போ சொல்கிறேன். அதை எல்லாரும் அதே மாதிரி படித்து கற்றுக்கலாம். பஞ்சமஸ்கந்தம் கற்றுக்கிறதுக்கு ஒரு உபயோகமாக இப்போ அந்த பஞ்சமஸ்கந்தத்தை படிக்கிறோம். பஞ்சமஸ்கந்தா அத பிரதமோத்யாயம் ராஜோவாச்ச பிரியவ்ரதோ பாகவதா आत्मा रामः कथं मुने गृहे रमत यन्मूलः कर्म बन्धः पराभवः ननूनं मुक्तसङ्गानां तादृशानां द्विजर्षभ गृहेष्वभिनिवेशोऽयं पुंसां भवितुमर्हति। महतां खलु विप्रर्षे उत्तमश्लोकपादयोः छायानिर्वृतचित्तानां न कुटुम्बे स्पृगामतिः। संशयोऽयं महान् ब्रह्मन् दारागारसुतादिषु सक्तस्य यत्सिद्धिरभूत् कृष्णे च मतिरच्युता। श्रीशुक उवाच बाढमुक्तं भगवद उत्तमश्लोकस्य श्रीमच्चरणारविन्दमकरन्दरसे आवेशितचेतसः भागवत परमहंसदैतकथां किञ्चिदन्तराय विगतां स्वां शिवतमां पदवीं न प्रायेण हिन्वन्ती। यर्हि वावह राजन् स राजपुत्रः प्रियव्रतः परमभागवतः नारदस्य चरणोपसेवया अञ्जसा अवगत परमार्थसतत्त्वः ब्रह्मसत्रेण दीक्षिष्यमाणः अवनितलपरिपालनाय आम्नातप्रवरगुणगणैकान्तभाजनतया स्वपित्रोपामन्त्रितः भगवति वासुदेव एव अव्यवधानसमाधियोगेन समावेशितसकलकारकक्रियाकलापः नैवाभ्यनन्दत् यद्यपि तदप्रत्याम्नातव्यं तदधिकरणे आत्मनः अन्यस्मादसतोऽपि पराभवमन्वीक्षमाणः। अतः भगवानादिदेवः एतस्य गुणविसर्गस्य परिब्रह्मणानुध्यानव्यवसितसकलजगदभिप्रायः आत्मयोनिः अखिलनिगमनिजगणपरिवेष्टितः स्वभवनात् अवततार। स तत्र तत्र गगनतले उडुपतिरिव विमानावलिभिः अनुपथम् अमरपरिवृढैरभिपूज्यमानः पथिपथि च वरूथसः सिद्धगन्धर्वसाध्यचारणमुनिगणैः उपगीयमानः गन्धमादनद्रोणीम् अवभासयन् उपससर्प। तत्र हवायेनं देवर्षिः हंसयानेन पितरं भगवन्तम् हिरण्यगर्भमुपलभमानः सहसैव उत्थाय अर्हणेन सह पिता पुत्राभ्याम् अवहिताञ्जलिः उपतस्थे। भगवानपि भारता तदुपनीतार्हणः सूक्तवाक्येन अतितराम् उदितगुणगणावतारसुजयः प्रियव्रतम् आदिपुरुषः तं सदयहासावलोकः इति होवाच। श्रीभगवानुवाच निबोधतादेतमृतं ब्रवीमि मासूयितुं देवमर्हस्य प्रमेयं वयं भवस्ते तदयेष महर्षिः वगाम सर्वे विवसायस्य दिष्टं न तस्य कश्चित् तपसा विद्यया वा न योगवीर्येण मनीषया वा नैवार्थधर्मैः परतस्त्वतो वा कृतं विहन्तुं तनुभृद्विभूयात्। भवाय नाशाय च कर्म कर्तुं शोकाय मोघाय सदा भयाय
सुखाय दुखाय च देहयोगम् अव्यक्त दिक्तम् जनतांग धत्ते यद्वाचि तन्त्याम् गुणकर्म दामभिस्सु दुस्तरिर्वत्स वयम् सुयोजिता सर्वे वागामो बलिमीश्वराय श्रोता न सीवद्विपते च दुष्पदः ईशाभि सृष्टम् ह्यवरुन्महिङ्ग दुःखम् सुखम् वा गुणकर्म सङ्गात् आस्थाय तत्तत्यदयुङ्क्तनाथाः तत्तुष्मतान्धा इव नीयमानाः मुक्तोऽपि तावत् विव्रियात् स्वदेहम् आरब्धमस्नन्नभिमानशून्याः यथानुभूतम् प्रतियात निद्रः किन्पन्यदेहाय गुणान्न वृङ्क्ते भयम् प्रमत्तस्य वर्णेष्वपि स्यात् एतः स आस्ते स षट् स पत्नः जितेन्द्रियस्यात्मरतिर्बुधस्य दीर्घाश्रमः किन्नु करोत्यवद्यम् यषट् स पत्नान् विजिगीषमाणो गृहेषु निर्विश्य एतेत पूर्वम् अत्येति दुर्गाश्रित ऊर्जितारीन् क्षीणेषु कामम् विचरेत्विपस्थित् त्वन्त्वब्जनाभाङ्घ्रि सरोजकोश दुर्गाश्रितो निर्जित षट् स पत्नः भुङ्क्वेग भोगान् पुरुषातिदिष्टान् विमुक्तसङ्गः प्रकृतिम् भजस्व श्रीशुक उवाच इति समभीतो महाभागवतः भगवतस्त्रिभुवनगुरोः अनुशासनम् आत्मनो लघुतया अवनतशिरोधरः बाढमिति सबहुमानमुवाह भगवानपि मरुणा यथावत् उपकल्पिता पतितिः प्रियव्रतनारदयोः अभिशमम् अभिशमीक्षमाणयोः आत्मसमवस्थानम् अवाङ्मनसम् क्षयमव्यवहृतम् प्रवर्तयन्नगमत् मनुरपि परेणैवम् प्रतिसन्धितमनोरथः सुरर्षिवरानुमतेन आत्मजम् अखिलधरामण्डलस्थितिगुप्तये आस्थाप्य स्वयम् अतिविषम विषय विषजलाशय आशायाः उपरराम इति हवाव स जगदीपतिः ईश्वरेच्छया अधिनिवेशितकर्माधिकारः अखिलजगद्बन्धध्वंसनपरानुभावस्य भगवद आदिपुरुषस्य अङ्ग्रियुगल अनवरतध्यानानुभावेन परिरन्धितकषायाशयः अवदातोऽपि मानवर्धनः महताम् महीतलमनुशशास अथ च दुहितरम् प्रजापतेर्विश्वकर्मण उपयेमे बर्हिष्मतीम् नाम तस्यामुभवाव आत्मजान् आत्मसमानशीलगुणकर्मरूपवीर्योदारान् दशभावयाम् बभूव कन्यान् च यवीयसीम् ऊर्जस्वतीम् नाम आग्नीध्र इत्मजिह्व यज्ञबाहु महावीर हिरण्यरेतो घृतपृष्ठ सवन मेधातिथि वीतिहोत्र कवयः इति सर्व एव अग्निनामानः एतेषाम् कविर्महावीरः सवन इति त्रय आसन्नूर्ध्वरे दशस्ते आत्मविद्यायाम् अर्भभावादारभ्य कृतपरिचयाः पारमहंस्यमेव आश्रमम् अभजन् तस्मिन्नुभवा उपशमशीलाः परमर्षयः सकलजीवनिकाया वासस्य भगवतो वासुदेवस्य भीतानाम् शरणभूतस्य श्रीमच्चरणारविन्द अविरतस्मरण अविगलित परमभक्तियोग अनुभावेन परिभावित अन्तर्हृदयाधिगते भगवति सर्वेषाम् भूतानाम् आत्मभूते प्रत्यगात्मन्येव आत्मनस्तादात्म्यम् अविशेषेण समीयुः अन्यस्यामपि जायायाम् त्रयः पुत्रा आसन् उत्तमस्तामसो रैवत इति मन्वन्तराधिपतयः एवम् उपशमायनेषु
स्वतनयेष्वथ जगदीपतिहि जगदीमर्बुदानि एकादश परिवत्सराणाम् अव्याहत अखिल पुरुषकार सार संभृत दोर्दंड युगला पीडित मौर्वी गुणस्तनित विरमित धर्म प्रतिपक्षः बर्हिष्मत्याश्च अनुदिनम् एधमान प्रमोद प्रसरण यौषिण्य व्रीडा प्रमुषित हासावलोक रुचिरक्षेल्यादिभिः पराभूयमान विवेक इव अनवबुध्यमान इव महामना बुभुजे यावदवभासयति सुरगिरिमनुपरिक्रामन् भगवानादित्यः वसुधातलम् अर्धेनैव प्रतपति अर्धेन अवच्छादयति तदा हि भगवदुपासन उपचित अतिपुरुषप्रभावः तदानभिनन्दन् समजवेन रथेन ज्योतिर्मयेन रजनीमपि दिनं करिष्यामीति सप्तकृत्वः तरणिमनुपर्यक्रामत् द्वितीय इव पतङ्गः ये वा उह तद्रथचरणनेमिकृतपरिखाताः ते सप्तसिन्धव आसन् यत एव कृताः सप्तभुवो द्वीपाः जम्बूप्लक्षशाल्मलीकुशक्रौञ्च शाकपुष्करसंज्ञाः तेषाम् परिमाणम् पूर्वस्मात् पूर्वस्मात् उत्तर उत्तरो यथासङ्ख्यम् द्विगुणमानेन बहिः समन्तत उपकृताः क्षारोद इक्षुरसोद सुरोद घृतोद क्षीरोद दधिमण्डोद शुद्धोदाः सप्तजलधयः सप्तद्वीपपरिखा इव अभ्यन्तरद्वीपसमानाः एकैकस्येन यथानुपूर्वम् सप्तस्वपि बहिर्द्वीपेषु पृथक् परित उपकल्पिताः तेषु जम्वादिषु बर्हिष्मतीपतिः अणुव्रतान् आत्मजान् आग्नीध्र इत्मजित्व यज्ञबाहु हिरण्यरेतो घृतपृष्ठ मेधातिथि वीतिहोत्रसंज्ञान् यथासङ्ख्येन एकैकस्मिन् एकमेव अधिपतिं विदधे दुहितरञ्च ऊर्जस्वतीं नाम उशनसे प्रायच्छत् यस्यामासीत् देवयानी नाम काव्यसुता नैवं विधपुरुषकार उरुक्रमस्य पुंसां तदङ्घ्रिरजसा जितषड्गुणानां चित्रं विदूर विगतः सकृदादधीत यन्नामधेयमधुना स जहाति बन्धम् स एवम् अपरिमितबलपराक्रमः एकदातुं देवऋषिचरण अनुशयन अनुपतित गुणविसर्गसंसर्गेण अनिर्वृतमिव आत्मानं मन्यमानः आत्मनिर्वेद इदमाह अहो असात्मनिष्ठितं यदभिनिवेशितोऽहम् इन्द्रियैः अविद्यारचित विषम विषयान्धकूपे तदा अलमलम् अमुष्यावणितायाः विनोदमृगं मां धिक् धिगिति गर्हयाञ्चकार परदेवताप्रसाद अधिगत आत्मप्रत्यवमर्शेन अनुप्रवृत्तेभ्यः पुत्रेभ्यः इमां यथादायं विभज्य भुक्तभोगाञ्च महिषीं मृतकमिव सह महाविभूतिमपहाय स्वयं निहितनिर्वेदः हृदि गृहीत हरिविहार अनुभावः भगवतो नारदस्य पदवीं पुनरेव अनुससार तस्य गवा एते श्लोकाः प्रियव्रतकृतं कर्म कोनु कुर्याद्विनेश्वरं यो नेमिनिम्नैरकरोत् छायां घ्रन् सप्तवादिधीन् भूसंस्थानं कृतं येन सरिद्गिरिवनादिभिः सीमा च भूतनिर्वृत्त्यै द्वीपे द्वीपे विभागशः भौमं दिव्यं मानुषं च महित्वं कर्मयोगजं यश्चक्रे निरयौपम्यं पुरुषाणुजनप्रियः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां
पञ्चमस्कन्धे प्रियव्रतविजये प्रथमोऽध्यायः। हरे नमः। स्मरणं गोविन्द गोविन्द। जय बोलो प्रेमिकेन्द्र सद्गुरुनाथ महाराज की। जय।